बोलो अयोध्या शाश्वत तीर्थ क्षेत्र की जय। चंदा प्रभु भगवान की जय। पार्श्वनाथ भगवान की जय। भव्यात्माओं, आज सबको ज्ञात हुआ है कि पौष कृष्णा एकादशी की तिथि है और 8वें तीर्थंकर भगवान चंदा प्रभु एवं 23वें तीर्थंकर भगवान पार्श्वनाथ का जन्म कल्याणक महोत्सव बड़े धूमधाम से पूरे देश के अंदर मनाया जा रहा है। आपने दिन में 2 बजे तक माधोराजपुरा गणी ज्ञानमती दीक्षा तीर्थ से भगवान पार्श्वनाथ का सुंदर अभिषेक देखा। अब शाश्वत तीर्थ अयोध्या में भगवान चंदा प्रभु और पार्श्वनाथ प्रभु को पालकी में विराजमान करके और पांडुक शिला तक भक्तगण ले गए। वहाँ पर पांडुक शिला पर दोनों तीर्थंकर भगवंतों की प्रतिमाओं का जन्माभिषेक हुआ। आज हमारे बीच में महाराष्ट्र से, नासिक से डॉक्टर मनोज दगड़े, सोनल दगड़े परिवार सहित आए हुए हैं और उनकी मातेश्वरी श्रीमती अर्चना कास्टलीवाल चांदवड़ महाराष्ट्र से हैं। इन सब ने मिलकर के एवं श्री रामपुर महाराष्ट्र से प्रसन्न जैन इंजीनियर, हस्तिनापुर से जम्बूद्वीप से इंजीनियर संयम जैन और भोपाल से हमारी अनुपमा जैन एडवोकेट, इन सभी भक्तों ने मिलकर भगवान का पांडुक शिला पर अभिषेक किया। अभिषेक के दृश्य आप देख रहे हैं। अभी अभी अभिषेक का कार्यक्रम संपन्न हुआ है और अब मंदिर जी में विराजमान भगवान चंदा प्रभु की खड्गासन प्रतिमा का अभिषेक चल रहा है। परम पूज्य गणिनी प्रमुख श्री ज्ञानमती माता जी के पावन संग सानिध्य में ये कार्यक्रम संपन्न हो रहे हैं और अयोध्या की धरती पर नित्य ही इस प्रकार से भगवंतों के कल्याणकों के कार्यक्रम किए जाते हैं और उनसे पूरा देश पुण्य का अर्जन करता है। अभी यहाँ पर कल्याण मंदिर स्तोत्र के द्वारा दीप आराधना का कार्यक्रम चलेगा। आप सब लोगों को जानना है कि भगवान पार्श्वनाथ के इस कल्याण मंदिर स्तोत्र से दीप आराधना को 1 सप्ताह हुआ है। आज इसका हम समापन करेंगे। काल सर्प दोष के लिए, उसके नाश के लिए और केतु ग्रह अरिष्ट की शांति के लिए आप सब लोगों को जिन जिन को ऐसा कुंडली में कोई दोष हो, उन बच्चों को, युवाओं को, सभी को इस दीप आराधना में बैठना है। और कल से पुनः अब दिन में 3:30 बजे से गोमट सार जीवकांड की क्लास चलेगी, जैसे 1 सप्ताह पहले तक चलती थी। हमने सभी भाई बहनों को, स्वाध्यायियों को बता रखा है कि 10 जनवरी को आपकी 33 गाथाओं की परीक्षा होने वाली है। 2 दिन हम थोड़ा सा रिवीजन करा के आगे की क्लास चलाएंगे। तो सभी लोग अपने अपने ग्रुप में कल की गोमट सार क्लास के लिए सूचना करें। इसके पश्चात भगवान चंदा प्रभु और भगवान पार्श्वनाथ का पालना झुलाया जाएगा। तब हम प्रारंभ कर रहे हैं कल्याण मंदिर स्तोत्र के द्वारा दीप आराधना का कार्यक्रम। भगवान चंदा प्रभु का ये सुंदर अभिषेक चल रहा है, जो कि अयोध्या शाश्वत तीर्थ के बड़े मंदिर में भगवान की प्रतिमा विराजमान है, उनका अभिषेक हो रहा है। और चलिए अब अयोध्या से आप दीप आराधना का कार्यक्रम देखेंगे, सब लोग कीजिएगा। प्रारंभ करें इंजीनियर संयम जैन और डॉक्टर मनोज दगड़े, इंजीनियर प्रसन्न जी जैन, सोनल दगड़े, सब लोग आ जाएं। जलोपासनाथ भगवान की जय। कल्याण मंदिर स्तोत्र की जय। कल्याण मंदिर मुदार मवध्य भेदी बीता भयप्रदम निंदित मंघ्रि पद्मम। संसार सागर निमज्ज दशेष जंतु पोतायमानमभिनम्य जिनेश्वरस्य। ओम ह्रीं भव समुद्र तरणे पोतायमान कल्याण मंदिर स्वरूपाय श्री पार्श्वनाथ निंद्रा दीपम निर्पामीति स्वाहा। यस्य स्वयं सुरगुरुर्गरिमाम्बुरासे स्तोत्रं सुविस्तृतमतिर्न विभुर्विधातुम्। तीर्थेश्वरस्य कमठस्मय धूमकेतुस्तस्याहमीश किल संस्तवनं करिष्ये। ओम ह्रीं कमठस्थ धूमकेतुपमाय श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। सामान्यतोऽपि तव वर्णयितुं स्वरूपमस्मादृशः कथमधीश भवन्त्यधीशा। द्रष्टोऽपि कौशिक शिशुर्यदि वा दिवान्धो रूपं प्ररूपयति किल किं घर्मरश्मिः। ओम ह्रीं त्रैलोक्याधीशा श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। मोहक्षयादनुभवन्नपि नात्मर्त्यो नूनं गुणान् गणयितुं न तव क्षमेत। कल्पान्तवान्तपयसः प्रकटोऽपि यस्मान् मीयेत केन जलधिर्ननु रत्नराशिः। ओम ह्रीं सर्वपीड़ा निवारका श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति। अभ्युद्यतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्य गुणाकरस्य। बालोऽपि किं न निज बाहुयुगं वितत्य विस्तीर्णतां कथयति स्वदीयाम्बुराशिः। ओम ह्रीं सुखविधायका श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। ये योगिनामपि न यान्ति गुणास्तवेश वक्तुं कथं भवति तेषु ममावकाशः। जाता तदेव समीक्षितकारितेयं जल्पन्ति वा निज गिरा ननु पक्षिणोऽपि। ओम ह्रीं अव्यक्त गुणा श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। आस्तामचिन्त्य महिमा जिन संस्तवस्ते नामापि पाति भवतो भवतो जगन्ति। तीव्रातपोपहत पान्थ जनान् निदाघे प्रीणाति पद्म सरसः सरसरो निरोपी। ओम ह्रीं भवाटवी निवारका श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। हृदवर्ति नित्यै विभो शिथिली भवन्ति जन्तो क्षणेन निबिडापि कर्म बन्धा। सद्यो भुजङ्गं मया इव मध्यभाग मभ्यागते वनशिखण्डिनि चन्दनस्य। ओम ह्रीं कर्मायि बन्धमोचना श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। मुच्यन्ते एव मनुजा सहसा जिनेन्द्र रौद्रैरुपद्रवसतैस्त्वयि वीक्षितेऽपि। गोस्वामिन् स्फुरति तेजसि दृष्टमात्रे चौरैरिवाशु पशवः प्रपलायमानैः। ओम ह्रीं सर्वोपद्रवहरणा श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। तं तारको जिन कथं भविनां तैव त्वामुद्वहन्ति हृदयेन यदुत्तरन्तः। यद्वदतिस्तरति यज्जलमेष नून मन्तर्गतस्य मरुतः सकिलानुभावः। ओम ह्रीं भवोदधि तारका श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। यस्मिन् हर प्रव्रतयोऽपि यतः प्रभावाः सोऽपि त्वया रतिपति क्षपितः क्षणेन। विद्यापिता हुतभुजः पयसाथ येन पीतं न किं तदपि दुर्धरवाडवेन। ओम ह्रीं हुतभुग्भय निवारका श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। स्वामिन्नल्पगरिमाणमपि प्रपन्नास्त्वां जन्तवः कथमहो हृदये दधाना। जन्मोदधिं लघुतरन्त्यतिलाघवेन चिन्त्यो न हन्त महतां यदि वा प्रभावः। ओम ह्रीं हृदयधारिमाण भव्यगण तारकाय श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। क्रोधस्त्वया यदि विभो प्रथमं निरस्तो ध्वस्तास्तदा वद कथं किल कर्म चौराः। प्लोष्यत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि। ओम ह्रीं कर्म चौर विध्वंसका श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। त्वां योगिनो जिन सदा परमात्मरूप मनवेशयन्ति हृदयाम्बुजकोशदेशे। भूतस्य निर्मलरुचिर्यदि वा किमन्य दक्षस्य सम्भव पदं ननु कर्णिकायाः। ओम ह्रीं हृदयाम्बुजान्वेषिता श्री पार्श्वनाथ निंद्रा दीपं निर्पामीति स्वाहा। ध्यानाजिनेश भवतो भविनः क्षणेन। देहं विहाय परमात्मदशां व्रजन्ति। तीव्रानलादुपलभावमपास्य लोके चामीकरत्वमचिरादिव धातुभेदः। ओम ह्रीं जन्म मरण रोगराशि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। अन्तः सदैव जिनयस्य विभाव्यसे त्वं भव्यैः कथं तदपि नाशयसे शरीरम्। एतत्स्वरूपमथ मध्यविवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावः। ओम ह्रीं विग्रह निवारकासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। आत्मा मनीषिभिरयं तद्भेद बुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभावः। पानीयमप्यमृतमित्यचिन्त्यमानं किं वा नो विकारमपाकरोति। ओम ह्रीं आत्मस्वरूप ध्येयासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। त्वामेव वीततमसं परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्ना। किं काच कामलिभिरीशसितोऽपि शङ्खो नो गृह्यते विविधवर्णविपर्ययेण। ओम ह्रीं परवादिदेव स्वरूप ध्येयासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। धर्मोपदेश समये सविधानुभावा दास्तां जनो भवति ते तरुरप्यशोकः। अभ्युद्गते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोकः। ओम ह्रीं अशोक वृक्ष प्रातिहार्योपशोभितासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। चित्रं विभो कथमवाङ्मुखवृन्तमेव विस्वक्पतत्यविरलासुरपुष्पवृष्टिः। त्वद्गोचरे सुमनसां यदि वा मुनीश गच्छन्ति नूनमद एव हि बन्धनानि। ओम ह्रीं पुष्पवृष्टि प्रातिहार्योपशोभितासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। स्थाने गभीर हृदयोदधि सम्भवायः पीयूषतां तव गिरः समुदीरयन्ति। पीत्वा यतः परम सम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्य जरामरत्वम्। ओम ह्रीं अजरामर दिव्यध्वनि प्रातिहार्योपशोभितासि पाशनाथ जिनेन्द्रादीपं निर्पामीति। स्वाहा। स्वामिन् सुदूरमवनम्य समुत्पतन्तो मन्ये वदन्ति शुचयः सुरचामरौघा। येस्मै नतिं विदधति मुनिपुङ्गवाय ते नूनमूर्ध्वगतयः खलु शुद्धभावः। ओम ह्रीं चामर प्रात्यार्योपशोभितासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। श्यामं गभीरगिरिमुज्ज्वल हेमरत्न सिंहासनस्थमिह भव्य शिखण्डिनस्त्वाम्। आलोकयन्ति रभसेन नदन्तमुच्चैश्चामीकरादिशिरसीव नवाम्बुवाहम्। ओम ह्रीं सिंहासन प्रात्यार्योपशोभितासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। उद्गच्छता तव क्षितिद्युतिमण्डलेन लुप्तच्छदच्छ अविरुशोकतरुर्बभूव। सान्निध्यतोऽपि यदि वा तव वीतराग नीरागतां व्रजति को न सचेतनोऽपि। ओम ह्रीं भामण्डल प्रात्यार्यो प्रभासते पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। भो भो प्रमादमवधूय भजध्वमेन मागत्य निर्वृति पुरीं प्रति सार्थवाहम्। एतन्निवेदयति देव जगत्त्रयाय मन्ये नदन्नपि नभः सुरदुन्दुभिस्ते। ओम ह्रीं दुन्दुभि प्रात्यार्योपशोभितासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विदुरयं विहताधिकारः। मुक्ता कलापकलितोरुसितातपत्र व्याजत्रिधाधृततनुर्ध्रुवमभ्युपेतः। ओम ह्रीं छत्रत्रय प्रात्यार विराजितासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। सेन प्रपूरित जगत्त्रय पिण्डितेन कान्ति प्रताप यशसामिव सञ्चयेन। माणिक्य हेम रजत प्रविनिर्मितेन सालत्रयेन भगवन्नभितो विभासि। ओम ह्रीं वप्रत्र विराजितासि पाशनाय निद्रा दीपं निर्पामीति। स्वाहा। दिव्यस्रजोजिन नमत्रिदशाधिपाना मुत्सृज्य रत्नरचितानपि मौलिबन्धान्। पादौ श्रयन्ति भवतो यदि वा परत्र त्वत्सङ्गमे सुमनसो न रमन्त एव। ॐ ह्रीं पुष्पमालानि सेवि चरणाम्बुजासि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। तं नाथ दुःखि तं नाथ जन्म जलधेर्विपराङ्मुखोऽपि यत्तारयस्य सुमतो निज पृष्ठलग्नान्। युक्तं हि पार्थिव निपस्य सतस्तवैव चित्रं विभो यदसि कर्म विपाकशून्यः। ॐ ह्रीं संसार सागर तारकासि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। विश्वेश्वरोऽपि जनपालक दुर्गतस्तं किं वाक्षर प्रकृतिरप्यलिपिस्तमीश। अज्ञानवत्यपि सदैव कथञ्चिदेव ज्ञानं त्वस्फुरति विश्वविकासहेतु। ॐ ह्रीं अद्भुत गुण विराजित रूपाय श्रीपार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। प्राग्भार संभृत नवांसि रजांसि रोषा दुत्थापितेन तानि कमठेन शठेन यानि। छायापितस्तव ननाथ हता हताशो ग्रस्तस्त्वभिरमेव परं दुरात्मा। ॐ ह्रीं रजोवृष्ट्यक्षोभ्यासि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। यद्गर्जदूर्जितगणौघमदम्भ्रभीमा भ्रस्यत्तडिन्मुसलमांसलघोरधारम्। दैत्येन मुक्तमत दुस्तरवारिदग्रे तेनैव तस्य जिन दुस्तरवारिकृत्यम्। ॐ ह्रीं कमठ दैत्य मुक्ति कमठ दैत्य मुक्त वारिधाराक्षोभ्याय श्री पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। ध्वस्तोर्ध्वकेश विकृताकृतिमर्त्यमुण्ड प्रालम्ब वृद्भयदवक्त्र विनिर्यदग्निः। प्रीतव्रजः प्रतिभवन्तमपीरितो यः सोऽस्याभवत् प्रतिभवं भवदुःखहेतुः। ॐ ह्रीं कमठ दैत्य प्रेषित भूत पिशाचादि अक्षोभ्याय श्री पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। धन्यास्त एव भुवनाधिप ये त्रिसन्ध्य माराधयन्ति विधिवद्विदुतान्यकृत्याः। पद्योलसत्पुलकपक्ष्मलदेहदेशः पादद्वयं तव विभो भुवि जन्मभाजः। ॐ ह्रीं त्रिकाल पूजनीयाय श्री पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। अस्मिन्न पारभववारिनिधौ मुनीश मन्ये न मे श्रवण गोचरतां गतोऽसि। आकर्णिते तु तव गोत्र पवित्रमन्त्रे किं वा विश्वविश्वधरी सविधं समेति। ॐ ह्रीं आपन्निवारकासि पार्श्वनाथेन्द्राय दीपं निर्पामीति। स्वाहा। जन्मान्तरेऽपि तव पादयुगं न देव मन्ये मया महितमीतदानदक्षम्। तेनेह जन्मनि मुनीश पराभवानां जातो निकेतनमहं मथिताशयानाम्। ॐ ह्रीं सर्वपराभवरणासि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। नूनं नमोऽतिमिरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि। मर्माविधो विधुरयन्ति हि मामनर्थः प्रोद्यत् प्रबन्धगतयः कथमन्यथैते। ॐ ह्रीं सर्वमनर्थमथनासि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या। जातोऽसि तेन जनबान्धव दुःखपात्रं यस्मात् क्रियः प्रतिफलन्ति न भावशून्यः। ॐ ह्रीं कहाँ गया? ॐ ह्रीं सर्वदुःखराशि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। तं नाथ दुःखि जनवत्सल हे शरण्य कारुण्य पुण्य वसते वशिनां वरेण्य। भक्त्या न ते मयि महेश दयां विधाय दुःखाकुरोदलन तत्परतां विदेहि। ॐ ह्रीं जगज्जीव दयालुवेशि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। निसंख्य सार शरणं शरणं शरण्य मासाद्य साधितिरिपुप्रतितावदानम्। त्वत्पादपङ्कजमपि प्रणिधान बन्ध्यो बन्ध्योऽस्मि चेदभुव भावन हाहतोऽस्मि। ॐ ह्रीं सर्वशान्तिकराय श्रीजिन चरणाम्बुजासि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। देवेन्द्र वन्दे विदिताखिल वस्तु सार संसार तारक विभो भुवनाधिनाथ। त्रायस्व देव करुणा हृदय मां पुनीहि सीदन्तमद्य भयदव्यसनाम्बुराशेः। ॐ ह्रीं जगन्नायकासि पार्श्वनाथेन्द्रादीपं निर्पामीति। स्वाहा। यद्यस्ति नाथ भवदङ्घ्रिसरोरुहाणां भक्ते फलं किमपि सन्तत संचितायाः। त्वन्मे त्वदेक शरणस्य शरण्य भूयः स्वामी त्वमेव भुवनेत्र भवान्तरेऽपि। ओम ह्रीं शरण शरणाय श्री पार्श्वनाथ निंदा दीपं निर्पामीति। स्वाहा। इत्थं समाहित धियो विधिवच्चिनेन्द्र सान्द्रोल्ल सत्पुलक कंचुकितांग भागा। त्वद्बिम्ब निर्मल मुखाम्बुज भद्रलक्ष्या ये संस्तनं तव विभो रचयन्ति भव्या। ओम चित्त समाधि सुसेविता श्री पार्श्वनाथ निंदा दीपं दीपं निर्पामीति। स्वाहा। जन नयन कुमुद चंद्र प्रभासरा स्वर्ग संपदो भुक्त्वा ते विगलित मल निचया अचिरान् मोक्षं प्रपद्यन्ते। ओम ह्रीं परम शांति विधायक श्री पार्श्वनाथ दीपं दीपं निर्पामीति। स्वाहा। जल पार्श्वनाथ भगवान की जय। कल्याण मंदिर स्तोत्र की जय। अब आप सभी को जानना है कि आज भगवान के जन कल्याणक के साथ साथ ये कल्याण मंदिर स्तोत्र दीप आराधना यहीं पर समापन की जाती है और कल से ही गोमट सार जीवकांड सार की कक्षा दिन में 3:30 बजे से चलेगी और संस्कृत व्याकरण की क्लास जैसे चल रही है चलेगी और 10 जनवरी को 33 गाथाओं की यानी 2 अध्याय की परीक्षा ली जाएगी आपकी, तो आपको ध्यान देना है। आज अयोध्या की धरती पर बहुत ही अच्छे से धूमधाम से भगवान चंदा प्रभु पार्श्वनाथ का जन्म तब कल्याणक यहाँ पर संपन्न हो रहा है प्रातःकाल से ही और अब सभी लोग मिलकर के पालना झुलाएंगे, सबको ले जाएंगे। पालना झुलाने के लिए भगवान का बाल स्वरूप जो रहता है, आज के दिन बनारस नगरी में देव इंद्र सभी ने आकर के पालना झुलाया था। आप सब भी भगवान ऋषभ देव प्रभावना अयोध्या तीर्थ प्रभावना रथ जो यहाँ पर अभी स्थित है और चंद दिनों में ही उसका प्रवर्तन अन्य प्रदेश में होने वाला है, उसमें स्थित पालने के अंदर एक पालना में भगवान चंदा प्रभु की प्रतिमा विराजमान है, एक पालना में भगवान पार्श्वनाथ की प्रतिमा विराजमान है। आपको ध्यान देना है कि ये गर्भ और जन्म दो कल्याणकों से पवित्र प्रतिमाएं गर्भ और जन्म कल्याणक की प्रतिमा रहती हैं जिनका पालना झुलाया जाता है। वर्तमान में भी अयोध्या तीर्थ प्रभावना रथ का प्रवर्तन राजस्थान प्रदेश में डूंगरपुर जिले में चल रहा है। वहाँ भी लोग बहुत ही धूमधाम से पालना झुलाते हैं। तो ध्यान रखना है ना ये पंचकल्याणक से प्रतिष्ठित है मूर्ति और ना अप्रतिष्ठित है। गर्भ और जन्म इन दो कल्याणकों से पवित्र प्रतिमा को भगवान के पालने में विराजमान किया जाता है और भक्तगण उस पालने को झुलाकर सौधर्म इंद्राणी जैसे ही पुण्य का अर्जन करते हैं। तो भव्यात्माओं, आज दो दो पालना एक साथ झुलाने का अवसर प्राप्त हो रहा है। अयोध्या तीर्थ प्रभावना रथ में स्थित स्वर्णमयी पालने में भगवान विराजमान हैं और पालना झुलाने का दृश्य चल रहा है। भगवान का पालना हमारे मैनेजर मनोज कुमार जी वहाँ पर पालना झुलवा रहे हैं, क्योंकि आज जो भी यात्रीगण आए हैं, नासिक महाराष्ट्र से डॉक्टर मनोज दगड़े का परिवार है, प्रसन्न कुमार जैन, इंजीनियर प्रसन्न जी जैन श्री रामपुर से आए हुए हैं महाराष्ट्र से, और हमारे इंजीनियर संयम जैन जो जैन इंसाइक्लोपीडिया के इंजीनियर हैं। आप सबके लिए जैन इंसाइक्लोपीडिया जो इंसाइक्लोपीडिया ऑफ जैनिज्म.com के नाम से है, जैन धर्म के ज्ञान का महासागर है। उस पूरे इंसाइक्लोपीडिया की देखरेख करते हैं हमारे इंजीनियर संयम जैन, वो भी इस समय अयोध्या में आए हैं और सभी लोग मिल करके भगवान का पालना झुला रहे हैं। आप सब अनुमोदना करें। रात्रि में भी आपकी अनुमोदना के लिए विशेष रूप से आरती के पश्चात पालना का कार्यक्रम रखा जाएगा, तो उसमें भी आप सब लोग सहभागी बनना। आज बनारस नगरी के अंदर भी बहुत धूमधाम के साथ भगवान पार्श्वनाथ की रथ यात्रा, पालकी यात्रा आदि करते हुए जन्म कल्याणक का महोत्सव।